विष्णुकवचं श्रीनारद उवाच भगवान् सर्वधर्मज्ञकवचं यत्प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो शनत्कुमार उवाच शृण्व्यामि विपेन्द्रकवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं मह्यं परं स्नेहाद् ते अतिगृह्यतरं तत्त्वं ब्रह्ममन्त्रोपविग्रहं जधृत्वा पठनाद् ब्रह्मा सृष्टिं धित्तर्नुते ध्रुवम् जधृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनाद्धारणात् शम्भो संहर्ता सर्वमन्त्रपेत् त्रैलोक्यजननी दुर्गा महिषादिमहाशुरान् वरदृप्ताञ्जगानैव पठनाद्धारणाद्यतः एवम् इन्द्रादिश सर्वे सर्वैस्सर्यैमवाप्नुयुः इदं कवचम् अत्यन्तगुप्तं कुत्रापि नो ददेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशये शाय परशिष्याय दत्वा मृत्यूमवाप्नुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतेः ईरुशिश्चलश्च नारायणः स्वयं धर्मार्थकाममख्येषु विनियोगः प्रकीर्तितः प्रणवो शिरः पातु नमो नारायणाय च बालं मि नेत्रजुगळमष्टार्णभक्तिमुक्तिदा क्लिङ्ग् पायात् काक्यर काक्यरशर्वमोहनः क्लिङ्कृष्णाय सदाघ्राणं गोविन्दायेति जुहिकां गोपीजनपदं वल्लभाय स्वाहाननं मम अष्टादशाक्षरो मन्त्रं कण्ठं पातु दशाक्षरः गोपीजनपदं वल्लभाय स्वाहा भोजद्वयम् क्लीँ लौं क्लीं श्यामळाङ्गाय नमः स्कन्दौ दशाख्यः क्लीं कृष्ण क्लीं करोपायात् क्लीं कृष्णाय गतोऽवतु हृदयं भुवनेशानि क्लीं कृष्णाय क्लींस्तनो मम गोपालाय अग्निजायन्तं कुक्खिजुघ्नं सदावतु क्लीं कृष्णाय सदा पातुं पार्श्वजुग्मं मनुत्तमं कृष्णगोविन्दकौकट्यां स्मराद्देवीं ज्युतौ मनोः अष्टाक्षरं पातु नाभिेतिध्यक्षरोऽवतु पृष्टं क्लीं कृष्णकङ्काळं क्लीं कृष्णाय द्युटन्तकः शकत्थिनी सततं पातुं श्रीं ह्रीं क्लीं कृष्णहृदयम् ओषप्ताखरः पायात् त्रयोदशाखरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपी जनवल्लवदन्ततः भयश्वाहेति पायुं पीं क्लीं ह्रीं श्रीं सदसार्णकः जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दक्षाः शरदशाक्षरः त्रयोदशाक्षरः पातु जङ्घे चक्रादुदायुधः अष्टादशाक्षरो ह्रीं श्रीं पूर्वको सर्वाङ्गं मे सदा पातु द्वारकानायको बले नमो भगवते पश्चात् वासुदेवाय तत्परं भाराद्योद्वादशो भाराद्योद्वादशार्णोऽयं प्राच्या मां सर्वदावतु श्रीं ह्रीं क्लीं च दशार्नस्तु क्लीं ह्रीं श्रीं गदाद्युदायुधो विष्णु मा ममशि रक्षतु ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदा भवतु तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहिते षोडशार्णोय नैऋत्यां दिशि रक्षतु क्लिङ्हृषिकेशदेशाय नमो मां वारुणेऽवतु अष्टदशार्नकामान्तो वायव्ये मां सदावतु श्रृङ्गाय कामकृष्णाय हृङ्गविन्दाय दुठो मनो द्वादशार्णात्मको विष्णु उत्तरे मांसदावतुरुत्तरे मांसदावतु वाग्भावं कामं कृष्णाय हृङ्गुविन्दाय तत्परं जनवल्लभान्ते भयस्वाहा हसौस्तताः द्वाविंशं त्रक्षरो मन्त्रो मामिश्यानि सदावतु कालीयस्य फणामध्ये दिव्यनृत्यं करोति तं <coughs> नमामि देवके पुत्र नृत्यराजान्युतं द्वात्रिशं दक्षरो मन्त्रो अप्यद्धो मां वतु कामदेवाय <coughs> विद्महे कामदेवाय विद्महे पुष्पबाणाय धीमहि अनङ्गः प्रचोदयात् एषामाप्नातु च धृद्वताः इति ते कथितं विप्रब्रह्ममन्त्रोगविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणमुखाच्युतं तव स्नेहान्ममाख्यातं प्रवक्तव्यर्न कस्यचेत् गुरुं प्रणम्य विधिवत् कवचं प्रपट्टे ततः सकृद्विस्तृं यथाज्ञानं सोऽपि सर्वतोपमयाः सन्तेषु सकलेष्वेव वेदेशिको नात्र संशयाः शतम अष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृता हवनी हवना हवनादिन्दशासेन कृत्वा तत्साधयद्ध्रुवं यदि स्यासिद्धकवचो विष्णुरेव भवेत्स्वयं भवेत् तस्य पुरश्चर्याविधानतः स्पर्धामुद् स्पर्धामुद्भय सततं लक्ष्मीर्वाणी वसे ततः पुष्पाञ्जल्यष्टकं दत्वा मूलेनैव पठेत् सकृत् दशवर्षसहस्राणां पूजया फलं माप्नुयात् भूर्जैर्विलिख्य रुटिकं भूर्जैर्विलिख्यगुटिकां स्वर्णस्थान् धारयेद्य कण्ठे वा दक्षिणे बाहो सोऽपि विष्णुर्न संशयाः अश्वमेधसहस्राणि वाजपेयश्रतानि च महादानादिजानेभ्य प्रादक्षिणं भुवस्तथा कलार्नाहन्ति तानेभ्य सकृदुच्चारणात्ततः कवचस्य प्रसादेन उक्तो भवेन्नरः त्रैलोक्यं चोभयात्येव त्रैलोक्यविजयी भवेत् इदं कवचम् अज्ञात्वा जेद्यः पुरुषोत्तमं शतलक्ष्यप्रजोप्तो शतलक्ष्यप्रजोप्तोऽपि न मन्त्रस्तस्य सिध्यति इति विष्णुकवचं समाप्तम्